मित्राणी शुभ संध्या। कॉन्ट्रैक्ट हाई स्कूल टीचर विंशति द्वाविंशति निमित्तं ये संस्कृत विद्यार्थिनः सिद्धतां कुर्वन्ति तेषां कृते सत्रमिदं अत्यंतं महत्वपूर्णमस्ति। सत्रे वयं चर्चां कुर्मः भाषा शिक्षणस्य अथवा भाषा कौशलस्य तृतीयं कौशलं पठन कौशल संपर्के। पूर्वं वयं श्रवण कौशलं पुनश्च भाषण कौशलं संपर्के चर्चां कृतवन्तः। यदि भवन्तः तद् न दृष्टवन्तः उपरि आई बटन मध्ये लिंक अस्ति तत्र गत्वा द्रष्टुम् अर्हन्ति। प्रारंभं कुर्मः एव भाषा शिक्षणस्य यानि चत्वारि कौशलानि सन्ति तेषु अस्माकं तृतीयं कौशलं भवति पठनम् एव। जानीमः एव प्रारम्भिकसमये आगच्छति श्रवण कौशलं। छात्राणां यदि भाषा कौशलस्य विकासं करणीयम् अस्ति तदर्थम् अस्माकं प्रारम्भिकसमये श्रवण कौशले ध्यानं दातव्यं, द्वितीय भाषण कौशले, तृतीय पठन कौशले एव ध्यानं दातव्यं। येन छात्राणां किं भवति भाषा कौशले बुद्धि भवति। यथा मातृभाषाया दक्षता वृद्धि भवति छात्राणां, हिंदी भाषाया अपि छात्राणां दक्षता बुद्धि भवति। तस्य कारणं किम् अस्ति प्रारंभिकसमये ते भाषां शृण्वन्ति। यथा उत्कलीया छात्राः सन्ति उत्कलस्य अधिकाधिक जनाः लघु शिशवः अपि हिंदी भाषाया अपि वदन्ति। तस्य कारणं किं ते दूरदर्शनात् हिंदी भाषां शृण्वन्ति। अनन्तरं तं दूरदर्शनात् अपि हिंदी भाषां श्रुत्वा वाक्य एकम् अथवा द्वयम् अपि वदन्ति। तदनन्तरं हिंदीं पठन्ति। कदाचित् ते हिंदी भाषा लेखितुं समर्थाः न भवन्ति किन्तु हिंदी भाषा वक्तुं समर्थाः भवन्ति। कारणं प्रारम्भिकसमये श्रवण कौशलस्य विकासः तेषां भवति। किन्तु आंग्लभाषायाः भिन्ना स्थितिः भवति। न तु आंग्लभाषायाः अस्माकं श्रवणं भवति, न तु भाषणं भवति, न तु पठनं भवति। साक्षात् पठनं आरम्भ भवति अथवा लेखनस्य आरम्भ भवति, अधिकाधिक लेखनस्य एव आरम्भ भवति। अतः किं भवति तेषां भाषा शिक्षणे तथा पारंगता न आगच्छति, ऊर्ध्वगतिं ते न प्राप्नुवन्ति। किन्तु अन्यभाषा मातृभाषा अथवा हिन्दीभाषाया तेषां दक्षता वृद्धिः भवति। तथैव संस्कृते कथं छात्राणां वयं भाषाकौशलस्य विकासं कुर्मः तस्मिन् विषये इदानीं पश्यामः। अधिकाधिक पठनकौशलविषये चर्चामेव अद्य कुर्मः। पश्यामः पठनकौशलस्य विकासं किमर्थं करणीयं, पठनकौशलस्य विकासद्वारा छात्राणां कः लाभः भवति, एतद्वयमपि पश्यामः। पुनश्च पठनकौशलस्य विकासनिमित्तं समुचितविधिः का अस्ति तदपि अत्र चर्चां कुर्मः। इतोपि परीक्षोपयोगिनः ये प्रश्नाः सन्ति तानपि अत्र चर्चां कुर्मः। पश्यन्तु भाषा शिक्षणाय यदि तृतीयं सोपानं भवति तद्भवति अस्माकं पठनकौशलमेव। प्रथमे अस्ति श्रवणं, द्वितीये भाषणं, तृतीये भवति पठनकौशलम्। अतः पठनकौशलस्य विकासः अस्माकं तृतीयसोपानेव करणीयम् अस्ति एव। छात्राः श्रवण अपेक्षया पठनेन अधिकं ज्ञानं लभन्ते। यदि पश्यन्तु ये कोऽपि छात्राः भवन्तु, छात्राः इति केवलं न नाम सर्वे अपि भवन्तु, तेषां श्रवण अपेक्षया श्रवण यावत् वयं स्मरामः तावत् अधिकं वयं किं कुर्मः पठित्वा ज्ञानार्जनं कुर्मः। यदर्थम् एव भवन्तः पीडीएफ इच्छन्ति। अहं यदा समूहे पीडीएफ प्रेषयामि तदा अनुक्षणमेव बहवः जनाः पास्वर्ड एव वदन्ति, पास्वर्ड किम् अस्ति वदन्तु। ते पठितुम् इच्छन्ति, अधिकाधिक सन्ति ते तु न इच्छन्ति, किन्तु केचन सन्ति अनुक्षणमेव पास्वर्ड इच्छन्ति। तस्य कारणं किम् अस्ति पठितुम् इच्छन्ति। श्रवणम् एकवारं शृणुमः अनन्तरं तत्सर्वम् अस्माकं मस्तिष्कात् गच्छति एव, चिरस्थायी न भवति। किन्तु एकवारं यदि तमेव विषयं यदि वयं पठामः चेत् तं विशेषः विषयः किं भवति अस्माकं मस्तिष्के स्मृतिपटले चिरदिननिमित्तं चिरदिनार्थं सः स्मरणे एव भवति। अतः वयं किं कर्तुं पारयामः श्रवण अपेक्षया यदि वयं पठामः तेन अस्माकम् अधिकज्ञानप्राप्तिः भवति। पठनकाले चक्षुः कार्यत्रयं करोति। यदि वयं पठामः तस्मिन् काले अस्माकं चक्षुः कार्यत्रयं करोति। एकः भवति गति, गतिं करोति, अग्रे अग्रे गच्छति, अग्रे गच्छति पुनः पृष्ठे आगच्छति, अग्रे गच्छति पृष्ठे आगच्छति। द्वितीय अस्ति स्मृति, पुनश्च सः चक्षुः किं करोति प्रत्येकं विषयं दृष्ट्वा एव स्वस्य स्मृतिपटले अपि स्थापयति। स्मृतिपटले इत्युक्ते अस्माकं शरीरस्य स्मृतिपटले स्थापयति। यत् चक्षुः यस्य न भवति सः कदापि पठितुं न पारयति। तेषां कृते भिन्नरूपेण वेल्ली अक्षरम् अस्ति किन्तु स्मृतिशक्तिवर्धननिमित्तमपि किम् आवश्यकं चक्षुः कार्यम् अधिकं भवति। पुनश्च अस्ति पश्चात् गति, अर्थात् प्रारम्भिकसमये गतिमध्ये किं करोति अक्षरं दृष्ट्वा गच्छति, स्मृतिमध्ये स्थापयति, यदि कुत्रचित् शङ्का भवति पुनः पृष्ठे आगच्छति, पुनः पृष्ठे पठित्वा तत् गच्छति। यदि अत्र एकं पङ्क्तिम् अहं किमपि लिखामि चेत् तत् पङ्क्तिं भवतः अवगन्तुं न पारयन्ति चेत् किं कुर्वन्ति एकवारं तत् तं पङ्क्तिं पठन्ति पुनश्च
अवगमनं न भवति चेत् द्वितीयवारं तदेव पंक्तिं पठितुं पुनः पृष्ठे आगच्छन्ति, तदेव भवति पश्चात् गति। अतः पठनकाले चक्षुः कार्यत्रयं करोति, गति, स्मृति, पश्चात् गति। परवर्तिबिन्दुः अस्ति, पश्यन्तु। यदि वयं कमपि विषयं यदि चिरकालं स्मर्तुम् इच्छामः, अर्थात् स्मरणशक्ति मध्ये स्थापयितुम् इच्छामः, तदर्थम् अस्माकं किं करणीयं? शान्तशुद्धचित्तेन एषः एव पठनीयम्। भवन्तः द्रष्टुम् अर्हन्ति ये केऽपि महापुरुषाः भवन्ति ते उच्चस्वरेण न पठन्ति, ये केऽपि उत्तमाः छात्राः भवन्ति विद्यालयेषु ते मौनेन वा पठन्ति, शान्तचित्तेन एव पठन्ति। अतः शान्तशुद्धचित्तेन सह यदि वयं पठामः चेत् वयं विषयान् वयं चिरकालम् अस्माकं स्मरणशक्ति मध्ये स्थापयितुं शक्नुमः एव। अत्र मुख्यबिन्दुद्वयं भवति। प्रथमबिन्दुः अस्ति पठनार्थं यदि कथं पठनीयं, शान्तशुद्धचित्तेन पठनीयं। द्वितीयविषयः अस्ति श्रवणापेक्षया पठनेन छात्राणां स्मरणशक्ति अधिकं भवति, ते अधिकं विषयं पठितुं शक्नुवन्ति एव। पठनस्य श्रेणीविभागे एकवारं पश्यन्तु। पठनस्य अपि श्रेणीविभाग त्रिषु भागेषु अस्माकं पठनं विभक्तः अस्ति। प्रारम्भिकसमये अस्ति मुखरता, द्वितीय अस्ति भाषा ग्रहणीयता, तृतीय अस्ति पठनगति। एवं प्रकारेण पठनम् अस्माकं त्रिषु भागेषु विभक्तः अस्ति एव। मुखरता इत्युक्ते किं? प्रारम्भिकसमये पश्यन्तु मुखरता इत्युक्ते किं, तत्तु अनन्तरं पठामः। मुखरता इति बिन्दुः अपि द्विषु भागेषु विभक्तः, एकम् अस्ति श्वस्वरपठनं, द्वितीयम् अस्ति मौनपठनं। सस्वरपठनमपि त्रिषु भागेषु विभक्तः, लययुक्तपठनं, मौखिकपठनं, आक्षरिकपठनं। एतेषां विषये अग्रे वयं चर्चां कुर्मः। मौनपठनमपि तथैव द्विषु भागेषु विभक्तः, एकमस्ति यन्त्रवत्पठनं, द्वितीयमस्ति अपघोषपठनं। परवर्तिबिन्दुः अस्ति भावग्रहणीयता। भावग्रहणीयता किं भवति? द्विषु भागेषु विभक्तः, एतस्य भागद्वयं भवति। एकमस्ति गहनपठनम्, अन्यमेकमस्ति विस्तृतपठनं। गहनपठनम् इत्युक्ते किं? पश्यन्तु एकवारं, विकासार्थक यः पठनं भवति अथवा सन्दर्भयुक्तं यः पठनं भवति तदेव भवति गहनपठनं। विस्तृतपठनं पश्यन्तु, आधारितपठनं अथवा विमर्शात्मकपठनमेव भवति विस्तृतपठनमेव। अन्ते अस्ति पठनगति, मन्दपठनं, सामान्यपठनं, द्रुतपठनं। एवं प्रकारेण अस्माकं किं पठनगति त्रिषु भागेषु विभक्तः, मन्दपठनमेकमस्ति, द्वितीय अस्ति सामान्यपठनं, तृतीय अस्ति द्रुतपठनम्। एतेषां विषये अग्रे वयं चर्चां कुर्मः। एतद् सारणीं भवन्तः किञ्चित् स्क्रीन्शाट् स्वीकृत्य स्थापयन्तु, कदाचित् एतस्मात् सन्दर्भात् डैरेक्ट् प्रश्नः भवितुम् अर्हति एव, साक्षात् प्रश्नः, यथा मन्दपठनं कस्य अन्तर्भुक्तः भवति इति। अतः एतस्य स्क्रीन्शाट् एव स्वीकृत्य स्थापयन्तु, PDF अपि एतस्य अहं प्रेषयामि एव। पश्यन्तु प्रारम्भिकसमये अस्ति मुखरता। मुखरता इत्युक्ते किं? सम्पूर्णविषयं मुख्यस्थापनम् एव मुखरता भवति। विद्यालये वयं पश्यामः केचन जनाः भवन्ति सम्पूर्णविद्यां तेषां मुखे भवति, तदेव अस्ति मुखरता। मुखेन प्रकाशितं पठनं मुखपठनं, यद्वयं मुखेन पठामः तदेव अस्ति मुखपठनं। पठनमेव मुखेन एव भवति, मुखं विना तु पठनं न भविष्यति एव। उच्चस्वरेण पठनं न स्वीकरणीयः, कदापि उच्चस्वरेण अस्माकं न पठनीयं। किमर्थम् इत्युक्ते उच्चस्वरेण पठामः चेत् तत्र अधिकः बलः गच्छति, अधिकः बलं गच्छति चेत् समयस्य अपि नष्टं भवति, अधिककालं पठितुं वयं न पारयामः। अतः सर्वदा अस्माकं किं करणीयं? मौनेनैव पठनीयम्, उच्चस्वरेण, शब्दयुक्तं तु पठनीयमेव, किन्तु बहु उच्चस्वरेण न पठनीयं, तेन स्मृतिशक्ति नष्टं भवति, पुनश्च अधिककालपर्यन्तं वयं विषयान् अपि स्मर्तुमपि न शक्नुमः, समयः गच्छति, बलमपि गच्छति। मुखरतपठनं पूर्वमेव उक्तवान् अहं, मुखरतपठनं द्विविधं भवति, एकमस्ति सस्वरपठनं, अन्यमेकमस्ति मौखिकपठनं वा मौनपठनं। किमर्थं मौखिकं नास्ति? मौनपठनं। सस्वरपठनम् इत्युक्ते किं? यत् स्वरेण सह पठामः तदेव स्वस्वरपठनं, स्वरयुक्तं यत् पठनमस्ति तदेव स्वस्वरपठनं। गद्यं भवतु, पद्यं भवतु, सुभाषितं भवतु, नीतिवाणी भवतु, यत्किमपि अस्ति तत्सर्वं भवति अस्माकं सस्वरपठनं, स्वरेण सह वयं पठामः। सुभाषितानि भवति चेत् वयं स्वरेण गायामः, पद्यमस्ति चेत् तदपि वयं स्वरेण गायामः। अतः किमस्ति? सस्वरपठनं अपि स्वरेण सह पठामः चेत् विषयः अपि स्मृतिमधुरः अपि भवति। श्लोकादीनां सस्वरगानीयं, ये अस्माकं श्लोकाः सन्ति तेषां श्लोकानां गानं सर्वदा सस्वरं भवेदेव। गद्यरूपेण पठामः चेत् कदापि कस्यापि स्मर नाम किं
श्रवणं कर्तुमेव केचन न इच्छन्ति। सस्वरं पठनमपि चतुर्षु भागेषु विभक्त अस्ति। एकमस्ति लययुक्त पठनं, मौखिक पठनं, आक्षरिक पठनं, गृह पठनं। सर्वेषु विषयेषु ये सामान्य रूपेण एकमेकं बिंदु पठामि। लययुक्त पठनं प्रारंभिक समये अस्ति लययुक्त पठनं। लय इत्युक्ते श्लोकम् अस्ति, सुभाषितम् अस्ति, लयेन सह एव वयं गायामः, तदेव अस्ति लययुक्त पठनं। लययुक्त पठने वयं कवितां पठितुं शक्नुमः, सुभाषितानि पठितुं शक्नुमः, प्रहेलिकाः पठितुं शक्नुमः एव। परवर्ती अस्ति मौखिक पठनं। मौखिक पठनं भवति अत्र मुखस्य उद्घाटनं न भवति, केवलं पठनं चलति एव मौखिक रूपेण। परवर्ती अस्ति आक्षरिक पठनं। आक्षरिक पठने किम् अस्ति, एकमेकम् अक्षरं दृष्ट्वा पठन्ति एव, यथा केचन बालान् भवन्तः द्रष्टुम् अर्हन्ति एव आक्षरिक पठने, एकमेकं शब्दं दृष्ट्वा पठन्ति, यथा ओडिया भाषा एकस्य संवादपत्रं कथं पठन्ते, यथा समाज इति लिखितम् अस्ति, स मौर्याकर मा ज अनन्तरं भवति समाज, एवं प्रकारेण पठनविधिः भवति आक्षरिक पठनं। एकमेकम् अक्षरं दृष्ट्वा ते पठन्ति। ओडिया भाषा इतोपि लघु बालाः भवन्ति, मौर्य ओकार मो र, नौर्याकर ना म, मोरो ना म, एकमेकम् अक्षरं दृष्ट्वा ते पठन्ति, अतः तदेव भवति आक्षरिक पठनं। तदुपरान्त अस्ति गृहपठनं। गृहपठनम् इत्युक्ते गम्भीरस्वरेण पठनमेव गृहपठनम् इति उच्यते एव। अतः कदाचित् प्रश्न नाम साक्षात् प्रश्न भवितुम् अर्हति, लययुक्तपठनम् अथवा मौखिकपठनम् अथवा आक्षरिकपठनं कस्य पठनस्य अन्तर्भुक्त वक्तुं पारयामः, सस्वरपठनस्य अन्तर्भुक्त इति। परवर्तिबिन्दुं प्रति गच्छामः। मौनपठनम् इति प्रश्नः अस्ति, अत्र मौनपठनविषये विषयः अस्ति, नाम मुखरत द्विषु भागेषु विभक्त आसीत्, एकमासीत् सस्वरपठनम्, अन्यमेकमासीत् मौनपठनं। मौनपठनं नाम किम् एकवारं पश्यामः। शब्देन विना पठनं मौनपठनं। यत्किमपि विषयं वयं पठामः तत्र किं भवति, शब्दम् आगच्छति, मुख उद्घाटनं नाम शब्दम् आगच्छति एव, तत्र संशयः एव नास्ति, किन्तु यत् पठनं शब्देन विना प्रचलति तदेव भवति मौनपठनं, यत्र शब्दस्य आवश्यकता एव न भवति। अनेन किं भवति, स्मरणशक्तिः वर्धते, नाम मौनेन यदि पठामः चेत् तेन किं कः लाभः भवति, नाम अस्माकं स्मरणशक्तिः वर्धते, उच्चस्वरेण पठामः, शब्दं कृत्वा पठामः चेत् अधिकं बलं गच्छति, तत्र अस्माकं स्मरणशक्तिः अपि नष्टं भवति, अतः मौनेन पठामः चेत् स्मरणशक्तिः अपि वर्धते। स्वप्रकोष्ठे, कक्षाप्रकोष्ठे, यानेषु, रेलस्थानकेषु एता विधिः प्रचलति। यथा कक्षासु किं भवति, स्वप्रकोष्ठ यदि प्रकोष्ठः भवान् एकाकी अस्ति चेत् तत्र चिन्ता नास्ति, किञ्चित् स्वरं कृत्वा पठति चेत् समस्या नास्ति, किन्तु कक्षाप्रकोष्ठः यत्र शिक्षकाः छात्राः भवन्ति, कोलाहलं कुर्वन्ति, छात्राः कोलाहलं कुर्वन्ति, अतः तेषां ध्वनिः भवतः कर्णं प्रति आगच्छति, इतोपि तेषाम् अधिकं ध्वनिं कृत्वा पठनीयं, येन भवतां कर्णं प्रति भवान् यत् पठति तद् आगमिष्यति, अतः तस्मिन् स्थाने किं करणीयं, मौनेन पठनीयं। मौनेन पठन्ति चेत् तत्र साक्षात् मुखस्य उद्घाटनं तु भवति एव, अथवा सामान्यरूपेण भवति, किन्तु विषयम् अस्माकं स्मरणशक्तिं प्रति साक्षात् गच्छति एव। अतः कक्षाप्रकोष्ठः भवतु, यानेषु नाम यानेन यदि गच्छति चेत् तस्मिन् स्थाने तु भवान् उच्चस्वरेण पठितुं न पारयिष्यति, यदि पठिष्यति चेत् तत्र कश्चन भविष्यसु साक्षात् ताडयिष्यति एव, अतः तेषु स्थानेषु किं करणीयम्, अस्माकं यानेषु, स्वप्रकोष्ठ नाम कक्षाप्रकोष्ठेषु अथवा रेलस्थानकेषु एतादृशस्थानेषु मौनेनैव पठनीयमेव। वयं चलचित्रेषु पश्यामः, कुत्रचित् नायकः अथवा नायिकाः यदि पुस्तकं पठन्ति चेत् अथवा यानेषु अथवा रेलयानेषु अथवा व्योमयानेषु गच्छन्ति चेत् तेषु स्थानेषु एकमेकं पुस्तकं स्वीकृत्य ते पठन्ति एव, अतः तस्य कारणं किं, मौनं पठन्ति, अनेन स्मरणशक्तिवर्धनं भवति। अतः कुत्र कुत्र एषा विधिः प्रचलति, नाम कक्षाप्रकोष्ठे भवतु अथवा यानेषु रेलस्थानकेषु एव सा पद्धतिः उत्तमा एव अस्ति। परवर्तिबिन्दुः अस्ति कोलाहलः, यत्र भवति तत्रापि भवितुम् अर्हति। अनेन किं भवति, जनः क्लान्तः अपि न भवति, क्लान्तः अपि न भवति, मौनं पठामः चेत् अत्र कः कथं वा क्लान्तं वयं भवामः, अत्र श्रमः एव न भवति, अतः क्लान्तमपि वयं भवितुं न शक्नुमः एव। अधिकपरिश्रमस्य अपि आवश्यकता न भवति, अधिकपरिश्रमस्य अपि आवश्यकता नास्ति, यतोहि वयम् अनन्तरं पठामः एव, अस्माकं पठनक्रिया चलति एव, अधिकपरिश्रमः अपि अत्र नास्ति। प्रथमविषयः अस्ति क्लान्तः न भवति, शरीरस्य कश्चन अङ्गः प्रचलति चेत् तत्र अधिकं बलं गच्छति,
यत्र अस्माकं शरीरस्य अङ्गः न प्रचलति तस्मिन् स्थाने तु वयं क्लान्तो न भविष्यामः एव, अत्र अधिकपरिश्रमस्यापि आवश्यकता न भवति। एतद् एतादृशं पठनमपि द्विविधम् अस्ति, मौनपठनम् एकमस्ति यन्त्रवत् पठनम्, अन्यमेकमस्ति अवघोषपठनम्। अर्थात् यन्त्रवत् पठनं नाम किं? मौन अवस्थायां शीघ्रं शीघ्रं पठनं, यथा भवन्तः द्रष्टुमर्हन्ति संवादपत्रं, संवादपत्रं कथं भवन्तः पठन्ति? प्रारम्भिकसमये मुख्य बिन्दु यत् अस्ति तदेव पठन्ति। भारते अद्य कोरोना संक्रमणजनानां संख्या वर्धिता, अनन्तरम् अनुक्षणं पठन्ति। भारत एम्स् रिपोर्ट् अनुसारं भारते अद्य एतावत् संख्या, शीघ्रम् एकस्वरेण एव वेगेनैव पठन्ति। तदेव अस्ति मौन अवस्थायां शीघ्रं शीघ्रं यत् पठनमस्ति तदेव अस्ति यन्त्रवत् पठनमेव। यथा यन्त्रं पठति शीघ्रं शीघ्रं कार्यं करोति, तथैव पठनं तदेव तादृशं पठनमेव मौन अवस्थायाम्। अन्यमस्ति अवघोषपठनम्। अवघोष नाम सामान्यत्र कण्ठस्य उच्चारणं भवति, किञ्चित् स्वरेण एव पठनीयं। यथा परीक्षायाः पूर्वदिवसे पठामः, परीक्षायाः पूर्वदिवसे वयम् उच्चस्वरेण उच्चारणं कृत्वा न पठामः, तस्मिन् स्थाने वयं सामान्यकण्ठस्वरेण एव अस्माकं पठनक्रियां चालयामः। अतः मौनपठनम् अपि द्विविधम् अस्ति, एकमस्ति यन्त्रवत् पठनम्, अन्यमेकमस्ति अवघोषपठनम्। अत्यन्तमहत्त्वपूर्णप्रश्नद्वयं वर्तते, अतः किञ्चित् ध्यानेन सह भवन्तः अपि पश्यन्तु एतदेव। मौनपठनं कतिविधं? द्विविधम्, एकमस्ति यन्त्रवत् पठनम्, अवघोषपठनं। शीघ्रं शीघ्रं पठनम् अथवा यन्त्रवत् पठनं मौनपठनस्य एव अन्तर्भूतः अस्ति। पश्यन्तु अत्र चित्रमाध्यमेन किञ्चित् वयम् आलोचनां कुर्मः। पठनं द्विविधम् अस्ति, मुखरता द्विविधा अस्ति, सस्वरपठनं मौनपठनं। कक्षासु इदानीं चलति छात्राः स्वरेण एव एतत् सर्वं कुर्वन्ति, अतः एतत् सस्वरपठनं चलति। मौनपठनं छात्रः नाम मुक्तरूपेण उपविशति, अनन्तरं सः स्वयं पठति। यथा पुस्तकालयेषु भवतु, पुस्तकालयस्य एतत् चित्रमेव, सामान्यतः तत्र शब्दमेव न आगच्छति, तदेव अस्ति मौनपठनं। अत्र मौनपठनमपि द्विविधमेव। अग्रे अस्ति भावग्रहणीयताविषये, ततः पूर्वं किञ्चित् दर्शयितुम् इच्छामि। चित्रद्वयं पश्यन्तु, भावग्रहणद्यापि द्विविधम् अस्ति, एकमस्ति गानपठनम्, अन्यमेकमस्ति विस्तृतपठनम्। भावग्रहणीयता इत्युक्ते किं? भावम् अवग्रहणम् एव, अर्थात् विषय अवगमनं यदा भवति तदेव अभवत् एव भावग्रहणीयता। अनया विषयभावं छात्राः हृदयङ्गमं कुर्वन्ति। यत् विषयं वयं पाठयामः भावग्रहणीयताद्वारा छात्राणां विषयभावं हृदयङ्गमं भवति। भावग्रहणीयता अपि द्विविधम् अस्ति, एकमस्ति गहनपठनम्, अन्यमेकमस्ति विस्तृतपठनम्। गहनपठनं नाम किम् एकवारं पश्यन्तु। अत्यधिककष्टेन बहु परिश्रमेण चिन्तनेन यत् पठनं भवति तदेव भवति गहनपठनम्। इत्युक्ते अत्यधिककष्टं कृत्वा, कश्चन विषयः अस्ति तद् विषयं पठितुं वयं किं कुर्मः? बहु कष्टं कुर्मः। यथा परीक्षा अस्ति, परीक्षासु आङ्ग्लविषयः इति एकः अस्ति एव। संस्कृतछात्राणां कृते तु आङ्ग्लविषये अधिकं कष्टं भवति, अतः किं भवति? ते तस्मिन् क्षेत्रे बहु परिश्रमं कुर्वन्ति। बहु परिश्रमं कृत्वा, बहु चिन्तनं कृत्वा यत् पठनं भवति तदेव अस्ति गहनपठनमेव। गहनपठनमपि किम् अस्ति? द्विविधं वर्तते। यथा विकासार्थं पठनं, स्वस्य विकासनिमित्तं कदाचित् अस्माकं यत् पठनं चलति तदेव अस्ति गहनपठनम्, अथवा सन्दर्भ अन्तर्गतः अस्ति। इत्युक्ते यदि मौखिकपरीक्षा अस्ति, मौखिकपरीक्षास्थाने एव अधिकाधिकगहनपठनस्य वयं द्रष्टुं पारयामः एव गहनपठनं। यथा इण्टर्व्यू अस्ति, इण्टर्व्यू पूर्वदिवसे इण्टर्व्यू कारः किं प्रश्नं करिष्यति, कः प्रश्नं करिष्यति, तदर्थं वयं किं कुर्मः? यथा पठामः अथवा यथैव वयं पठामः तदेव अस्ति गहनपठनम्। इत्युक्ते सम्पूर्ण अभिज्ञानशाकुन्तलम् इत्युक्ते सम्पूर्णम् अभिज्ञानशाकुन्तलं पठामः। यदि पठामः चेत् रघुवंशं चेत् सम्पूर्ण रघुवंशं वयं बहु परिश्रमं कृत्वा पठामः, एतत् सर्वमेव भवति गहनपठनस्य अन्तर्भुक्त एव। अन्यमेकम् अस्ति सन्दर्भपठनम्। इत्युक्ते स्वविकासाय पठनं यद्भवति तदेव अस्ति गहनपठनं, पुनश्च सन्दर्भयुक्त अस्ति चेत् तदपि गहनपठनस्य अन्तर्भुक्त। अन्यमेकमासीत् यथा भावग्रहणे द्विविधम् आसीत् खलु, एकमासीत् गहनपठनम्, अन्यमेकम् आसीत् विस्तृतपठनं। सम्प्रति विस्तृतपठनविषये पश्यन्तु, विषयपाठनकाले यदि सन्धिसमासकारकादिविषये विस्तृतविवरणं प्रदानं भवति तर्हि तदेव विस्तृतपठनम् इति उच्यते। अर्थात् यदि किमपि विषयं वयं पठामः, तस्मिन् स्थाने किं भवति? सन्धिसमासकारकादिविषये वयं पठामः, विस्तृतचर्चां तस्मिन् स्थाने यदि कुर्मः चेत् तदेव अस्ति विस्तृतपठनम्। अर्थात् विषयपठनकाले यथा चर्चां चलति तदेव अस्ति विस्तृतपठनम्।
कुत्रचित् अलंकार विषये चर्चां भवति, लघुबालानां कृते सन्धिसमासकारकादि विषये चर्चां चलति, छन्दविषये चर्चां चलति, विस्तृत नाम विषयेन विषय अन्तर्भुक्त यदि अधिकप्रवेशः भवति तदेव अस्ति विस्तृतपठनमेव। तत्पूर्वमेव आसीत् तत् आधारितपठनं पुनश्च विमर्शात्मकपठनम्, एतस्य अंशद्वयं भवति। आधारितपठनम् इत्युक्ते किम्? अन्यविषयं न दृष्ट्वा केवलं प्रासङ्गिकविषयं पठनीयं, यथा अस्माकं प्लस् टु प्लस् त्री मध्ये चलति सम्पूर्णं यथा अस्ति मेघदूतस्य पूर्वमेघ केवलं, तदर्थं वयं किं कुर्मः, वयं केवलं पूर्वमेघमेव पठामः न तु अन्यभागम्, अतः तथैव पठनं भवति आधारितपठनं। द्वितीयमस्ति विमर्शात्मकपठनं, पूर्वं पुनश्च आगामिविषयेन सह ज्ञानप्राप्तिः भवति, विमर्शात्मकचर्चां कृत्वा यथा ये पठन्ति नेट् निमित्तं ये सिद्धतां कुर्वन्ति तादृशं पठनं किं भवति नाम विमर्शात्मकपठनं, तत्र विमर्शः चलति, विगतदिने किम् अभवत्, पूर्व इदा यथा अस्ति अस्माकं पूर्वमेघ इति अस्ति, मङ्गलाचरणे किं किम् अस्ति तस्मिन् क्षेत्रे अपि चर्चां कुर्वन्ति, अग्रे अन्ते अनन्तरमपि यद् भविष्यति तस्मिन् विषये अपि चर्चां कुर्वन्ति, छन्द अलङ्कारविषये अपि चर्चां कुर्वन्ति, तादृशं पठनम् अस्माकं चल भवति विमर्शात्मकपठनं। पश्यन्तु भवन्तः चित्रेपि द्रष्टुं पारयन्ति गहनपठनं, छात्राः सन्ति अत्र समूहे, एते समूहे स्थित्वा किं कुर्वन्ति गहनरूपेण पठनं चालयन्ति स्वस्य, सामूहिकरूपेण अपि वयं कर्तुमपि शक्नुमः एव। अन्ते अस्ति विस्तृतपठनं, एकः छात्रः अस्ति अथवा शिक्षकः भवति स तत्र सन्धिसमासव्याकरण इत्यादि विषये अपि चर्चां कृत्वा अपि स पाठयति, अतः तत् तादृशं पठनं चलति विस्तृतपठनम्। इत्युक्ते गहनपठनम् इत्युक्ते विषये अन्तर्भुक्तः अस्ति, वयं सामूहिकरूपेण उपविश्य तस्मिन् विषये चर्चां कृत्वा पठितुं शक्नुमः। विस्तृतपठनम् इत्युक्ते सन्धिसमासविषये कश्चन अस्ति ज्ञानी सः किञ्चित् चर्चां कृत्वा अथवा शिक्षकः तत्र चर्चां कृत्वा पाठयति तदेव भवति विस्तृतपठनम्। अन्ते आसीत् पठनस्य त्रिविधम् आसीत् खलु, मुखरता भावग्रहणीयता अन्ते आसीत् पठनगति, सम्प्रति पठनगतिविषये पश्यन्तु। पठनगति अपि अस्माकं किम् अस्ति सामान्यतः त्रिविधं वर्तते, एकमस्ति मन्दपठनं, पुनश्च अस्ति सामान्यपठनम्, अन्ते अस्ति द्रुतपठनम्। एकवारं पश्यन्तु, क्षम्यतां, यन्त्रवत् पठनम् इत्युक्ते भिन्नम् आसीत्, द्रुतपठनम् अहम् उक्तवान् कदाचित्, यन्त्रवत् पठनं नाम शीघ्रं शीघ्रं पठनम्। पठनगति त्रिविधम्, एकमस्ति मन्दपठनं, सामान्यपठनं, द्रुतपठनम्, एवं प्रकारेण पठनगति त्रिविधं भवति। इतोपि किमस्ति गति इत्युक्ते किं भवन्तः अवगच्छन्ति नाम स्पीड्, आङ्ग्लभाषा स्पीड् भवति, तदेव अस्ति। उच्चैपाठ निषिद्धः स्यात् त्वरां च परिवर्जयत्, एकं वाक्यमपि वर्तते उच्चैपाठं निषिद्धः, उच्चस्वरे पठनीयं, त्वरा च परिवर्जयत्, त्वरा नाम शीघ्रं शीघ्रमपि न पठनीयम्, उच्चस्वरेण न पठनीयं पुनश्च शीघ्रं शीघ्रमपि न पठनीयम्। कथं पठनीयं? शुद्धेन अचलचित्तेन पठितव्यं प्रयत्नतः, इत्युक्ते शुद्धेन शुद्धरूपेण उच्चारणं कृत्वा अचलचित्तेन अर्थात् स्थिरचित्तेन पठितव्य प्रयत्नतः। सर्वदा कथं पठनीयम् इत्युक्ते कीदृशं पठनाय अस्माकं प्रयासः करणीयः, शुद्धपठनं भवेत्, पुनश्च स्थिर चित्तयुक्तं स्थिरमनयुक्तं यदि पठामः चेत् तेन अस्माकं बहु लाभः भवति। कीदृशपठनं निषिद्ध इति कदाचित् प्रश्नः शक्यत् भवितुम् अर्हति, उच्चैपाठः निषिद्धः, त्वरा च परिवर्जयेत्। पठनगति त्रिविधम् आसीत्, यथा मन्दपठनं, सन्निपठनं, एव मन्दपठनं भवति। यथा अहं कदाचित् आङ्ग्लपुस्तिकां पश्य नाम स्वीकरोमि विद्यालये, अस्माकम् आङ्ग्लपुस्तिका आङ्ग्लपत्रिकाम् आगच्छति, पुस्तिका तु नास्ति पत्रिकाम् आगच्छति, इदम् आङ्ग्लपत्रिकां धृत्वा यथा अहं पठामि नाम कथं पठामि, सन्नै एकमेकं वाक्यमेव पठामि, यथा वान्स् अपन् ए टैम्, देर् वाज् ए लायन्, एवं प्रकारेण सामान्यशब्दाः सन्ति चेत् तथैव पठितुं शक्नोमि एव, किञ्चित् कष्टयुक्तशब्दाः भवन्ति चेत् तत्र सन्नै पठामि, तदेव अस्ति मन्दपठनं। यथा लघुबालानां कृते साहित्यपुस्तकानि भवन्ति, अतः मन्दपठनमपि सन्नै पठनं मन्दपठनमेव उच्यते। लघुबालाः भवन्तु, यथा अस्माकं कृते अपि संस्कृतपत्रिकां भवतु आङ्ग्लपुस्तिकां भवतु, वयं भाषां जानीमः किन्तु तस्मिन् क्षेत्रे अस्माकं तथा त्वरा नास्ति, शीघ्रतां नास्ति, यथा मातृभाषाक्षेत्रे अस्ति। द्वितीयम् अस्ति सामान्यपठनं, पठनकाले कुत्रचित् यदि संशयः भवति चेत् तर्हि तदेव पुनः पठनं सामान्यपठनं भवति, यथा
इदानीम् अहमेव कृतवान् साक्षात् भवन्तः द्रष्टुं पारयन्ति। यन्त्रवत् पठनकाले शीघ्रं शीघ्रं पठनस्थाने द्रुतम् इति उक्तवान्, अतः तस्य पुनर्निर्व अत्र मार्जनं कृतवान्। तथैव अस्माकं पठनकाले कुत्रचित् यदि शब्दस्य उच्चारणं न भवति, कुत्रचित् यदि संशयः भवति चेत् तदेव वाक्यं वयं किं कुर्मः, पुनरेकवारं पठामः, तदेव अस्ति अस्माकं सामान्यपठनम्। इत्युक्ते एकं वाक्यम् अथवा एकं प्रसङ्गं यदि वारद्वयं त्रयं पठामः तदेव अस्ति अस्माकं सामान्यपठनम् इति। तृतीयः अस्ति द्रुतपठनं। द्रुतपठनम् इत्युक्ते शीघ्रं शीघ्रं पठनं, यथा यन्त्रवत् पठनं, यन्त्रं कार्यं करोति द्रुतं शीघ्रं शीघ्रं कार्यं करोति, तदेव अस्ति अस्माकं द्रुतपठनं। शीघ्रं शीघ्रमेव यन्त्रवत् यथा पठति तथैव अस्माकं कार्यम्। इत्युक्ते यथा मातृभाषायाः एकं पुस्तकमस्ति, पुनश्च सः तत् पुस्तकं द्वितीय अथवा पञ्चमी कक्षायाः पुस्तकम् अस्ति, रामायणकथा इति षष्ठीकक्षा छात्राणां कृते अस्ति। रामायणकथां वयं कथं पठामः, बहु क्षिप्रगत्या पठामः ओडिया भाषया। अयोध्यारे जणे राजा थिले, तांकर नाम दशरथ, से बहुत प्रजावत्सल थिले, क्षिप्रगत्या पठामः। कदाचित् तथैव पुस्तकं यदि दशमी कक्षा, दशमी त्यजतु, इदानीं यदि द्वादशी कक्षा पुस्तकम् अस्ति, तत्र विषयः अस्ति इतिहास इति, इतिहास प्रसङ्गं पठनकाले तत्र बहु क्लिष्टशब्दाः सन्ति, अतः तथैव वयं पठितुं न शक्नुमः, तत्र सामान्यपठनं चलति। अतः एवं प्रकारेण पठनस्य गतिः अपि त्रिविधं भवति, एकमस्ति मन्दं सामान्यपठनम्, अन्ते अस्ति अत्र क्षम्यतां सामान्यपठनमिति वारद्वयम् अभवत्, अत्र यन्त्रवत् पठनमेव भवति अथवा द्रुतपठनं, भ्रमवशात् अत्र वारद्वयं सामान्यपठनम् इति एव लिखितम् अभवत् एव भवतु नाम। किमस्ति भवन्तः द्रष्टुमर्हन्ति, मन्दपठनम् इत्युक्ते इङ्ग्राजी पुस्तिकामस्ति, छात्रः संस्कृत अस्ति, सः आङ्ग्लपुस्त आङ्ग्लपत्रिकां पठितुं सः सम्यक् रूपेण न पारयति, अतः सः सन्नेह सन्नेह पठति, तदेव अस्ति मन्दपठनं। पुनश्च अस्ति सामान्यपठनं। सामान्यपठनम् इत्युक्ते अत्र संशयः भवति, सः किञ्चित् स्थित्वा पठति, अतः तदेव अस्ति सामान्यपठनं। अनन्तरं छात्रः शीघ्रक्षिप्रगत्या पठन्ति, तदेव अस्ति द्रुतपठनं। पठनकौशलस्य विकासं वयं छात्राणां कथं कुर्मः, तस्मिन् विषये सामान्यरूपेण चर्चां कृत्वा अग्रे गच्छामः। विद्यालयस्तरे अस्माकं यदि पश्यामः चेत् अस्माकं पठनं द्विविधम् अस्ति, छात्राणां विकासाय कथं वयं कुर्मः कक्षाशिक्षणे, न द्विविधं पठनं चलति। यथा प्रथमम् अस्ति सस्वरं पठनं, सस्वररूपेण यद्वयं पाठयामः तदस्ति सस्वरपठनं, यथा कवितां वयं वदामः तद् स्वरेण गायन्तु, तदेव अस्ति सस्वरपठनं। अन्यमेकम् अस्ति मौनपठनं, मौनेन यदि छात्राणां किमपि कार्यं कारयामः चेत् तदेव अस्ति मौनपठनं। सस्वरपठनस्य पठने स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति, यदि सस्वरेण यदि वयं पाठनं कुर्मः तत्र स्वरयन्त्रस्य प्रयोगः भवति, मुखस्य अपि प्रयोगः भवति, परिश्रमः भवति, अतः तत्र समयः गच्छति। श्रोतुं जनानाम् इच्छा तु अधिका भवति, किन्तु समयः नष्टः भवति, परिश्रमः अपि भवति। मौनपठने स्वल्पः परिश्रमः भवति, विषयमपि अस्माकं स्मरणे अधिकं दिनं पर्यन्तं तिष्ठति एव। मौनपठनस्य अभ्यासः छात्राणां कृते अत्यन्तम् आवश्यकम्, अतः सर्वदा अस्माकं ध्यानं भवेत् छात्राणां यथा मौनपठनस्य विकासः भविष्यति, तदर्थम् अस्माकं प्रयासः सर्वदा करणीयः, यतो हि अत्र परिश्रमः स्वल्पः अस्ति, पुनश्च समयस्य अपि नष्टः न भवति, विषये अपि स्मरणे भवति। तेन दीर्घकालं ते विषयान् पठितुं शक्नुवन्ति, अल्पेन कालेन अपि अधिकम् अध्येतुम् अपि शक्यते तेषाम्। छात्राणां पठनकौशलस्य विकासे इतोपि केचन अंशाः सन्ति। अत्र पठनकौशलस्य विकासनिमित्तं वयं किं कुर्मः, प्रारम्भिकसमये कथं तेषां पठनं पठनकौशलस्य विकासं कुर्मः, लघुबालानां कृते प्रथमविधिः अस्ति वर्णमालाविधिः, तेषां कृते वर्णमालां वयं पाठयामः, यथा अ आ इ उ एवं प्रकारेण उच्चारणं कृत्वा प्रारम्भिकसमये वर्णमालां पाठयामः। द्वितीये शब्दशिक्षणं कारयामः, तृतीये खण्डवाक्यं, चतुर्थे वाक्यशिक्षणं कुर्मः चेत् तेषां पठनकौशलस्य विकासः भवति। साक्षात् यदि तेषां कृते वाक्यं दद्मः चेत् कदाचित् ते पठितुं न शक्नुवन्ति। अ इति शब्दं दद्मः, आ इति शब्दं दद्मः, क इति क्षम्यतां क इति वर्णं दद्मः, क इति वर्णस्य तेषां ज्ञानात् परं क इति वर्णं प्रयुज्यकं शब्दं वदामः, क नाम कमलः। अनन्तरं वाक्यमेकं, कलमेन सः लिखति, एतत्तु कष्टं वाक्यम् अभवत् एव, कटकं राज्य कटकं नगरम्, एवं प्रकारे लघु लघु खण्डवाक्य, अनन्तरं बृहत्काय वाक्यं, कटकं राजधानी आसीत्, एतत् वाक्यशिक्षणं अभवत् एव। अर्थ अवगहनपूर्वकं पठनाय अवकाशप्रकल्पनम्,
छात्राणां यथा अर्थं ज्ञात्वा ते पठिष्यन्ति तदर्थं सर्वदा अस्माकं प्रयासः करणीयः एव। केवलं ते पठन्तु एवं नास्ति, अर्थं ज्ञात्वा पठन्तु तदेव अस्माकं लक्ष्यं भवेत्। उचितस्वरेण पठनम्, अविच्छिन्नतया पठनम्, तदर्थमपि अस्माकं प्रयासः करणीयः। उचितस्वरेण सह पठन्तु, पुनश्च अविच्छिन्नतया, यत्र कुत्रापि मध्ये नाम ब्रेक् न भूत्वा यथा ते पठिष्यन्ति तदर्थमपि अस्माकं लक्ष्यं भवेत्। विविधभाषागत चिह्नानि दृष्ट्वा पठनकौशले सम्पादनीयं, यत्र विरामचिह्न अर्धविरामचिह्नानि सन्ति तान् अपि दृष्ट्वा अपि पाठनीयं, येन किञ्चित् स्मृतिमधुरं भवति, ज्ञानमपि तथा प्राप्तं भवति। इदानीं केचन प्रश्नाः सन्ति, तेषां विषये सामान्यरूपेण चर्चां कुर्मः। अर्थम् अज्ञात्वा पठनम् इत्युक्ते किम्? अर्थम् अज्ञात्वा पठनम् इत्युक्ते किं भवति इति प्रश्नः अस्ति। उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। सामान्यपठनं, मन्दपठनं, द्रुतपठनं, लयपठनम्। अर्थम् अज्ञात्वा पठनम् इत्युक्ते किम्? अत्र समीचीनम् उत्तरं भवति मन्दपठनम् इति। मन्दपठनं कथं, किमर्थं भवति? अर्थं न जानामि अहम्, अहं स्वीकृतवान् एकम् इङ्ग्रजी पुस्तिकां, शब्दस्य अर्थं न जानामि, अतः अहं सन्ने सन्ने पठामि। समीचीनम् उत्तरम् अत्र मन्दपठनं। सामान्यपठनम् इत्युक्ते किं? यदि कुत्रचित् सामान्य संशयः भवति चेत् अहं तत् पुनः एकवारं पश्यामि, सर्वत्र अहं न पठामि। द्रुतपठनं यन्त्रवत् पठनं, लयपठनं सस्वरपठनं, तत् समीचीन उत्तरं भवति मन्दपठनं। विना शब्दं पठनं किं? शब्देन विना पठनं नाम किं? समीचीनम् उत्तरम् अस्ति मौनपठनमेव। यत्र शब्दं नास्ति तदेव मौनम् अस्ति, मौनपठनं। अन्तिमप्रश्नः अस्ति, श्रेणीगृहनिकटे उच्चाङ्ग पाठश्रवणे डे सृजति, श्रेणीकक्षा निकटे यदि उच्चस्वरेण पठामः चेत् तत्र का हानिः भवति? समीचीनविकल्पः भवति बाधा इति। श्रेणीगृहनिकटे उच्चाङ्गस्वरेण, उच्चाङ्गस्वरश्रवणेन बाधां सृजति। मित्राणि, एतदेव अद्यतनसत्रम् आसीत् यत्र वयं पठनकौशलसम्पर्के चर्चां कृतवन्तः। मिलामः आगामिसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।